वर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्रीश्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने व्यावहारिक प्रभवादि षष्ठिसंवत्सराणां मध्ये श्रीक्रोधिनाम संवत्सरे दक्षिणायने वर्षऋतौ श्रावणमासे शुक्लपक्षे चतुर्दश्यां शुभतिथौ भानुवासरयुक्तायाम् उत्तराषाढानक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकरण शुभयोग शुभकरण एवं गुण सकलविशेषणविशिष्टायाम् अस्यां चतुर्दश्यां शुभतिथौ श्रीभगवतः श्रीवासुदेवस्य दिव्याज्ञया श्रीवासुदेवप्रीत्यर्थम् अस्य देवदेवस्य भगवतो वासुदेवस्य श्रीभूमनीला पद्मावती नायिका समेत श्रीश्रीनिवासस्वामी सन्निधौ अस्याः देवदेव्याः भगवत्याः श्रीपद्मावती नायक्याः प्रीत्यर्थं राजराष्ट्राभिवृद्ध्यर्थं लोकक्षेमार्थं कल्याण महोत्सवकर्मणि కళ్యాణోత్సవానికి సమర్పించుకున్న ఉభయదాతలు మీ గోత్రం పేరు నక్షత్రం మీ శ్రీమతి యొక్క పేరు పిల్లల యొక్క పేరు నక్షత్రాన్ని మనసులో స్మరించుకోవలసిందిగా కోరుచున్నాం. கல்யாணோத்சவத்துக்கு சமர்ப்பித்த உபயகாரர்கள் உங்கள் கோத்திரம் பேரு நட்சத்திரம் உங்கள் வீட்டில் உங்களுடைய பேரு குழந்தைகளுடைய பேரு நட்சத்திரத்தை மனசில் நினைத்து கொள்ளும்படி கேட்டுக்கொள்கிறோம். सर्वेषां भक्तानां क्षेमस्थैर्य वीर्यविजय आयुः आरोग्य ऐश्वर्यानाम् अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं राजद्वारे सर्वकार्यानुकूलसिद्ध्यर्थं चिन्तितमनोवाञ्छाफलसिद्ध्यर्थं श्रीपद्मावती महालक्ष्म्याः परिपूर्णकृपाकटाक्षसिद्ध्यर्थं श्रीपाञ्चरात्र भगवच्छास्त्रोक्तविधानेन कल्याणमहोत्सवम् आचार्यमुखेन करिष्ये. श्रीपद्मावती प्रीयतां प्रीयतां भगवती पद्मावती. मंगलवाद्यम्.
बृहत्ते पदुसौम्यं मध्वायुर्दधत्यज्ञपाता अवेकृतं पादजोधो यो अभिरक्षातित्मना प्रजाः पोषपुरुधा विराजते पोधोत्यञ्जातवेदसंदेवं वाहन्ते वेदवाः दृशविश्वाय शौर्यम् पावकचक्रसा पुरण्यञ्जना तं वारुण पश्यसे देव्या अध्वर्यो आगतज्ञरथेन शौर्यत्वचा मध्वा यज्ञज्ञसमञ्जाथे तं प्रत्नथायं वेणश्चोदयच्छित्रं देवानाम् आनगिलाभिर्विदधे सुषस्ति विश्वानरसविता देवयेतो अपि यथा युवानो मत्सधानो विश्वं जगदभित्वे मनीषा यदद्य कच्चा वृत्रहं मुदगा अभिसौर्या सर्वं तदिन्द्रते वशे शरणर्ह विश्वदहर्षतो ज्योतिष्कृतस्य सूर्या विश्वमभासि रोचनं तत्सूर्यस्य देवत्वं तन्माहित्वं मध्याकर्तोर्विततज्ञ सञ्जभाराम् यदेदयुक्तहरितसधस्थादाद्रात्रे वासस्तनुते सिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्योरुपास्थे अनन्तमन्यदृषदस्य पाजः कृष्णमन्यद्धरित संभारं ते बन्महा असे सूर्यबलादित्य महा असे महस्ते सतो महिमापनस्य ते धादेव महा असे वत्सोर्यश्रवसा महा असे सत्रादेव महा असे मह्ना देवानामसूर्यः पुरोहितो विभुज्योतिरदाभ्यां श्रायन्दयव सूर्यं विश्वेदिन्द्रस्य भक्षता तसो निजाते जनामान ओजसा प्रतिभागन्नदे धिमा अद्य देवा उदिता सूर्यस्य निरग्नः साप्यप्रता निरावत्यात् तन्नो मित्रो वरुणो मामहं तामदितिः सिन्धुः पृथिवी उदद्योः आकृष्णेन रजसा वर्तमानो निवेशयन् अमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो याति भुवनानि पश्यन् प्रभावृजे स्वप्रया बर्हिरेषा मा विश्वते बभिरेटय्याते विषामक्तो रुषसः पूर्वहोतो वायुः पूषा स्वस्तये नियुत्वान् इन्द्रवायो बृहस्पतिं मित्राग्निं पूषणं भगम् आदित्यान् मारोदं गणं वरुणः प्राभिता भुवन्मित्रो विश्वाभिरुचिभिः करतान्न सुराधसः अधीन इन्द्रयशां विष्णो सजात्यानाम् हितामरुतो अश्विनाम्
तं प्रत्नधायं वेणश्चोदयद्ये देवास आन इळाभिर्विश्वेभिः सौम्यं मध्यो मासश्चर्षणे धृतः तं प्रत्नधायं वेणश्चोदयद्ये देवास आन इळाभिर्विश्वेभिः सौम्यं मध्यो मासश्चर्षणे धृतः अग्न इन्द्रवरुणमित्रदेवा शर्धप्रयन्त मारुतोत विष्णो उभाना सत्या रुद्रो अधग्नाः पूषा भगः सरस्वते जुषन्ता इन्द्राग्निमित्रावरुणादितिज्ञ स्वः पृथिवीं द्याम् मरुतः पर्वताम् अपः हुवे विष्णुं भूषणं ब्रह्मणस्पतिं भगन्नो शग्न सग्न सवितारमूतये अस्मै रुद्रामेघना पर्वता सौवृत्रहत्य भराहोतौ सजोषाः यशग्नसते स्तवते धाये वज्र इन्द्रज्येष्ठा अस्मान् अवन्तु देवाः अर्वाञ्च अद्या भवता यजत्रा वोहार्दिभय मानो व्ययेयम् त्रार्धं नो देवानुजरो वृकस्य त्रार्धं कर्ताद वपदो यजत्राः विश्वे अद्य मरुतो विश्वा ऊते विश्वे भवन्त्वग्नय समिद्धाः विश्वे नो देवा अवसागमन्तु विश्वमस्तु द्रविणं वाजो अस्मे विश्वे देवा शृणुते मग्हवं मे ये अन्तरिक्षे य उपद्यविष्ठा ये अग्निजिह्वा उत वा यजत्रा आसद्यास्मिन् बर्हिषे मादयध्वम् देवेभ्यो हि प्रथमं यज्ञेभ्यो मृतत्वज्ञसुवसे भागमुत्तमम् आदित्यापानज्ञसवितर्व्योर्नुषे नो चेनाजेविता मानुषेभ्यः प्रवायमच्छा बृहति मनीषा बृहद्रायं विश्ववारग्रथप्राम् युतद्यामानयुतः पत्यमानः कविः कविमे यक्षसि प्रयज्यो इन्द्रवायो इमे सुता उपप्रयोभिरागतम् इन्द्रो वा मुषं देहे मेत्रज्ञो वे पोददक्षं वरुणं च ऋषादसम् धियं धृता चेज्ञसाधं ता दस्रा युवाकवस्तुता नासत्या वृक्तबर्हिषः आयातज्ञरुद्रवर्तने तं प्रत्नधायं वेणश्चोदयत् विदद्यदि सरमारुग्णमद्रेर्महे पाथः पूर्व्यज्ञसध्र्यकः अग्रन्मयत्स्वपद्यक्षराणामच्छारवम् प्रथमाजानति गात् न हि स्पशमवेदन्नन्यमस्मात् वैश्वानरात् पूरयेतारमग्नेः ये मेनमवृधन्नमृता अमर्त्यं वैश्वानरं क्षेत्राजित्याय देवाः उग्रावेघनेनामृधा इन्द्राग्नेः वामहे तानो मृळात ईदृशे
उपास्मै गायता नरः पवमानयेन्दवे अभिदेवा यक्षते ये त्वा हि हत्ये मघवन्नवर्धन् येषाम्बरे हरिवो ये गयष्टौ ये त्वा नो नमो मदन्ते विप्राः पिबेन्द्र सोमज्ञसगनो मरुद्भिः जनेष्ठा उग्रसहसेतुराय मन्द्र को ज्येष्ठो बहुलाभिमानः अवर्धन्निन्द्रं मरुतश्चितद्र माता यद्वीरं दधनद्धनिष्ठा आतो न इन्द्रवृत्रहन्नस्माकमर्धमागहि महान् महेभिरोतिभिः त्वमिन्द्रप्रतोर्तेष्वभिविश्व असि स्पृधाः असस्तिह जनिता विश्वतोरसि त्वन्तोर्यतरोष्यतः अनोते सुष्मं त्वरयन्तमीयतो क्षोणे शिशुन्नमातरा विश्वास्ते स्पृधस्नथयन्तमन्यवे वृत्रं यदिन्द्रतोर्वासि यज्ञो देवानां प्रत्येते सुम्नमादित्यासो भवतामृळयन्ताः आवोर्वाचे स्वमतर्ववृत्त्या दग्नहोश्चिद्यावरे को वित्तरासत् अदब्धेभिः सवितः पायुभिष्टज्ञ शिवेभिरद्य परे पाहिनो गयम् हिरण्यजिह्वस्वपिताय नव्यसे रक्षामाकृर्नो अघशज्ञ स ईशता प्रवीरयाशु च यो दद्रिरे वामध्वर्युभिर्मधो मन्दसुदासाः बहवायो नियुतो याह्यच्छापि वा सुतस्यान्धसो मदाया गाव उपावतावतं महे यज्ञस्य रप्सुधा उभाकर्णा हिरण्यय काव्ययो राजाने शुक्रत्वा दक्षस्य दुरोणे विषादसा सधस्थ देव्या अध्वर्यो आगतज्ञरथेन सौर्यत्वचा मध्वा यज्ञसमञ्जाथे तं प्रत्रथायं वेनश्चोदयत् तिरश्चेनो वितातो रश्मिरेषा मधस्वेदासी द्वपरेस्वेदासीत् एतोद्धा आसन् महिमाना आसन् स्वधा अवस्थात् प्रयतेः परस्तात् आरोदसे अपर्णदा स्वार्महज्जातं यदेन मपसो अधारयन् सो अध्वराय परिणीयते कविरत्यो न वाजसातये च नो हितः उग्धभिर्हृत्रहन्त मायामन्दाना चिता गिरा आङ्गोषैराविवासतः उपानस्वो नभो गिरः शृण्वन्त्वमृतस्य ये सुमृळेका भवन्तु नः ब्रह्माणि मे मतयश्रज्ञसुतासस्वष्मयर्थे प्रभृतो मे अद्रिः आशासते प्रतिहर्यन्त्युग्धे माहरे वगतस्तानो अच्छा अनुत्तमाते मघवन्नकर्णुनत्वा वां अस्ति देवता विदानः न जायमानो न शाते न जातो यानि करिष्याकृणुः प्रवृद्धा
तदिदास भुवनेषु ज्येष्ठं यतो जज्ञ उग्रस्त्वेषण्ड्रम्णः सद्यो जज्ञानो निरीणाति शत्रूननु यं विश्वे मदन्त्यो माः इमा उत्वा पुरोवसो गिरो वर्धन्तो याममाम् पावकवर्णाशु च यो विपश्चितो विस्तोमै तनूषत यस्यायं विश्व आर्यो दासस्येवधिपा अरिये तिरश्चेदर्ये ऋषमे पवीरवि त्वभ्येत्स्व अद्यते रयेः अयज्ञसहस्रमृषेभ्यः सहस्कृतः समुद्र एव पप्रथे सत्यस्व अस्य महिमा गृणेशवो यज्ञेशो विप्रराज्ये अदब्धेभिः सवितः पायुभिष्टज्ञ शिवेभिरद्य परे पाहि नो गयम् हिरण्यजुह्वस्सु विताय नव्यसे रक्षा मा गर्नो अघशज्ञ स ईशत भ्रातृव्यान् प्रेति नुदते सहसा जातान् इति पश्चात् जनिष्यमानान् अग्नेः भागः असि इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञामुखं वै अग्निः यज्ञमुखमिति यज्ञामुखं दीक्षा यज्ञमुखमिति यज्ञामुखं ब्रह्म यज्ञमुखमिति यज्ञामुखं त्रिवृदिति त्रिवृत् यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति नृचक्षसामिति नृचक्षसां भागः असि इति दक्षिणतः शुश्रुवागं सः वै नृचक्षस इति नृचक्षसः अन्नं धाता जाताय एव अस्मै अन्नम् अपीति दधाति तस्मात् जातः अन्नम् अत्ति जनित्रं स्मृतं सप्तदश इति सप्तादशः स्तोमः इति आह अन्नं वै जनित्रम् अन्नं सप्तदश इति सप्तादशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते मित्रस्य भागः असि इति पश्चात् प्राण इति प्राणः वै मित्रः अपान इत्यपानः वरुणः प्राणापानाविति प्राण अपानौ एव अस्मिन् दधाति दिवः वृष्टिः वाताः स्मृताः एकविगंश इत्येकाविगंशः स्तोमः इति आह प्रतिष्ठित्य इति प्रतिस्थित्यै प्रतिष्ठेति प्रतिस्था वै एकविगंश इत्येकाविगंशः प्रतिष्ठित्य इति प्रतिस्थित्यै इन्द्रस्य भागः असि इति उत्तरत इत्युत्तरतः ओजः वै इन्द्रः ओजः विष्णुः ओजः क्षत्रम् ओजः पञ्चदश इति पञ्चादशः ओजः एव उत्तरत इत्युत्तरतः धत्ते तस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति वसूनां भागः असि इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञामुखं वै वसवः यज्ञमुखमिति यज्ञामुखं रुद्राः यज्ञमुखमिति यज्ञामुखं चतुर्विगंश इति चतुः विगंशः यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति आदित्यानां भागः असि इति दक्षिणतः अन्नं वै आदित्याः अन्नं मरुतः अन्नं गर्भाः अन्नं पञ्चविगंश इति पञ्चविगंशः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अन्नम् अद्यते अदित्यै भागः असि इति पश्चात् प्रतिष्ठेति प्रतिस्था वै अदितिः प्रतिष्ठेति प्रतिस्था पूषा प्रतिष्ठेति प्रतिस्था तृणव इति त्रिनवः प्रतिष्ठित्य इति प्रतिस्थित्यै देवस्य सवितुः भागः असि इति उत्तरत इत्युत्तरतः ब्रह्मा वै देवः सविता ब्रह्मा बृहस्पतिः ब्रह्मा चतुष्टोम इति चतुः स्तोमः ब्रह्मवर्चसमिति ब्रह्मा वर्चसम् एव उत्तरत इत्युत्तरतः धत्ते तस्मात् उत्तर इत्युत्तरः अर्धः ब्रह्मवर्चसितर इति ब्रह्मवर्चसीतरः
सावित्रवतीति सावित्रावती भवति प्रसूत्या इति प्रसूत्यै तस्मात् ब्राह्मणानाम् उदीचे सनिः प्रसूतेति प्रसूता धर्त्रः चतुष्टोम इति चतुः स्तोमः इति पुरस्तात् उपेति दधाति यज्ञमुखमिति यज्ञामुखं वै धर्त्रः यज्ञमुखमिति यज्ञामुखं चतुष्टोम इति चतुः स्तोमः यज्ञमुखमिति यज्ञामुखम् एव पुरस्तात् वीति यातयति यावाना भागः असि इति दक्षिणतः मासा आह वै यावा आह अर्धमासा इत्यर्धमासाः अयावाः तस्मात् दक्षिणावृत इति दक्षिणा आवृतः मासा आह अन्नं वै यावा आह अन्नं प्रजा इति प्राजाः अन्नम् एव दक्षिणतः धत्ते तस्मात् दक्षिणेन अद्यते ऋभूना भागः असि इति पश्चात् प्रतिष्ठित्य इति प्रतिस्थित्यै विवर्त इति विवर्तः अष्टाचत्वारिगुंश इत्यष्टाचत्वारिगुंशः इति उत्तरत इत्युत्तरतः अनयोः लोकयोः सवीर्यत्वायेति सवीर्यात्वाय तस्मात् इमौ लोकौ समावद्वीर्याविति समावत् वीर्यौ यस्य मुख्यवतीरिति मुख्यवतीः पुरस्तात् उपधीयन्त इत्युपाधीयन्ते मुख्यः एव भवति एति अस्य मुख्यः जायते यस्य अन्नवतीरित्यन्नवतीः दक्षिणतः अत्ति अन्नम् एति अस्य अन्नाद इत्यन्न अधः जायते यस्य प्रतिष्ठावतीरिति प्रतिष्ठावतीः पश्चात् प्रतीति एव तिष्ठति यस्य ओजस्वतीः उत्तरत इत्युत्तरतः ओजस्वी एव भवति एति अस्य ओजस्वी जायते अर्कः वै एषः यत् अग्निः तस्य एतत् एव स्तोत्रम् एतत् शस्त्रं यत् एषा विधेति विधात् विधीयत इति विधीयते अर्के एव तत् अर्क्यम् अनुवीति धीयते अत्ति अन्नम् एति अस्य अन्नाद इत्यन्न अधः जायते यस्य एषा विधेति विधा विधीयत इति विधीयते यः ऊच एनाम् एवं वेद सृष्टिः उपेति दधाति यथा सृष्टमिति यथा सृष्टम् एव अवेति रुन्धे न वै इदं दिवा नानक्तम् आसीत् अव्यावृत्तमित्यपि आवृत्तं ते देवाः एताः व्युष्टिरिति वि उष्टिः अपश्यन् ताः उपेति अदधता ततः वै इदं वीति औच्छत् यस्य एताः उपधीयन्त इत्युपाधीयन्त एवीति एव अस्मै उच्छति अथो इति तमः एव अपेति हते अग्ने जातान् प्रेति नुदानः सपत्नान् इति पुरस्तात्
विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागुस्तेजस्वानातपग्गुस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
अग्ने जातान् प्रेति नुदानः सपत्नान् इति पुरस्तात् उपेति दधाति जातान् एव भ्रातृव्यान् प्रेति नुदते सहसा जातान् इति पश्चात् जनिष्यमाणान् एव प्रतीति नुदते चतुश्चत्वारिगुंश इति चतुः चत्वारिगुंशः स्तोमः इति दक्षिणतः ब्रह्मवर्चसमिति ब्रह्म वर्चसं वै चतुश्चत्वारिगुंश इति चतुः चत्वारिगुंशः ब्रह्मवर्चसमिति ब्रह्म वर्चसम् एव दक्षिणतः धत्ते एतस्मात् दक्षिणः अर्धः ब्रह्मवर्चसितर इति ब्रह्मवर्चसीतरः षोडशः स्तोमः इति उत्तरत इत्युत्तरतः ओजः वै षोडशः ओजः एव उत्तरत इत्युत्तरतः धत्ते एतस्मात् उत्तरतोऽभिप्रयायीत्युत्तरतः अभिप्रयायी जयति वज्रः वै चतुश्चत्वारिगुंश इति चतुः चत्वारिगुंशः वज्रः षोडशः यत् एते इति इष्टके इति उपदधातीत्युपदधाति जातान् च एव जनिष्यमाणान् च भ्रातृव्यान् प्रणुद्येति प्रानुद्य वज्रम् अनुप्रेति हरति स्तृत्यै पुरीशवतीमिति पुरीशावतीं मध्ये उपेति दधाति पुरीशं वै मध्यम् आत्मनः सात्मानमिति सा आत्मानम् एव अग्निं चिनुते सात्मेति सा आत्मा अमुष्मिन् लोके भवति यः एवं वेद एताः वै असपत्नाः नाम इष्टकाः यस्य एताः उपधीयन्त इत्युपधीयन्ते यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा కలకల నవ్వు తోడ కలికి చూపుల తోడ కలకల నవ్వు తోడ కలికి చూపుల తోడ అలబలములు చేసి నీ అలమేలు మంగ కలకల నవ్వు తోడ కలికి చూపుల తోడ అలబలములు చేసి నీ అలమేలు మంగ కలకల నవ్వు తోడ కలికి చూపుల తోడ అలబలములు చేసి నీ అలమేలు మంగా బోనమింటిలోన నుండి పొద్దు వద్దు హరికి సేనగా వింత చవులు సేయించి బోనమింటిలోన నుండి పొద్దు వద్దు హరికి సేనగా వింత చవులు సేయించి వడ్డించేనంత తగకీలు గంటు తోడ ఆని పట్టి కాచుకున్నది అలమేలు మంగ తానే వడ్డించేనంత తగకీలు గంటు తోడ ఆని పట్టి కాచుకున్నది అలమేలు మంగ కలకల నవ్వు తోడ కలికి చూపుల
చూపులతోడ అలబలములు చేసి నీ అలమేలు మంగా కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసి నీ అలమేలు మంగా
మంగ అక్కరతో నిన్ను చూచి అలమేలు మంగ మిక్కిలి మేలుది అలమేలు మంగ అక్కరతో నిన్ను చూచి అలమేలు विनाव्यङ्कटेशं ननाथो ननाथः सदा व्यङ्कटेशं स्मरामि स्मरामि हरे व्यङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ